निशमय्य तवाथयानवार्तां भृशमार्ताः पशुपालबालिकास्ताः किमिदं कथं वितीमाः समवेताः परिदेवितान्यकुर्वन् करुणानिधिरेष नन्दसूनुः कथमस्तान् विसृजेदनन्यनाथाः वदनः किमुदैवमेवमासीत् इति तास्त्वद्गतमानसा विलेपुः चरमप्रहरे प्रतिष्ठमानः सह पित्रा निजमित्रमण्डलैश्च परितापभरं निदम्बिनीनां शमयिष्यन्यमुचः सखायमेकम् अचिरादुपयामि सन्निधिं वो भविता साधुमयैव सङ्गमश्रीः अमृताम्बुनिधौ निमज्जयिष्ये द्रुतमित्याश्वसिता वधूरकाशीः सविषादभरं स याज्ञमुच्चैः अतिदूरं वनिताभिरीक्ष्यमाणः मृदु तद्दिशि पातयन्नपाङ्गान् सबलो क्रूररथेन निर्गतो भूः अनसा बहुलेन वल्लभानां मनसा चानुगतोत वल्लभानां वनमार्तमृगं विषण्णवृक्षं समतीतो यमुनातडीमयासीः नियमाय निमज्य वारिणि त्वाम् अभिवीक्ष्याथरथेऽपि गान्धिनेयः विवशो जनि किं विदं विभोस्ते ननु चित्रं त्ववलोकनं समन्दात् पुनरेष निमज्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे अरिकम्बुगदाम्बुजैः स्फुरन्दं सुरसिद्धौकपरीतमालुलोके सतदा परमात्मसौख्यसिन्धौ विनिमग्नः प्रणुवन् प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धोः अनुवृत्त्या पुलकावृतो ययौक्ताम् किमु शीतलिमा महाञ्जले यत् पुलगोऽसा विधिचोदितेन तेन अतिहर्षनिरुत्तरेण सार्धं रथवासी पवनेश पाहि मां त्वम् सर्वत्र गोविन्दनाम संकीर्तनम् गोविन्द गो